श्री अट्टालसुन्दराष्टकं विक्रमपाण्ड्यवुवाच कल्याणाचलकोदण्डकान्तदोर्दण्डमण्डितं कबलीकृतसंसारं कलयेट्टालसुन्दरं कालकूटप्रभाजालकलङ्कीकृतकन्धरं कलाधरं कलामौलिं कलयेट्टालसुन्दरं कालकालं कलातीतं कलावन्तं च निष्कळं कमलापतिसंस्तुत्यं कलयेट्टालसुन्दरं कान्तार्धं कमनीयाङ्गं करुणामृतसागरं कलिकल्मषदोषज्ञं कलयेट्टालसुन्दरं कदम्बकाननाधीशं काङ्क्षितार्थसुरद्रुमं कामशासनमीशानं कलयेट्टालसुन्दरं सृष्टानि मायया येन ब्रह्माण्डानि बहूनि च रक्षितानि हतान्यन्ते कलयेट्टालसुन्दरं स्वभक्ता जनसन्तापपापपद्भङ्गतत्परं कारणं सर्वजगतां कलयेट्टालसुन्दरं कुलशेखरवंशोत्ता भूपानां कुलदैवतं परिपूर्णं चिदानन्दं कलयेट्टालसुन्दरम् अट्टालवीरश्रीशम्भोरष्टकं वरमिष्टदं पठतां शृण्वतां सद्यस्तोनोतु परमां श्रियम् इति श्रीहालस्य महात्म्ये विक्रमपाण्ड्यकृतम् अट्टालसुन्दराष्टकं सम्पूर्णम्।